वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः भवद्भ्यः हार्दं स्वागतं समर्पयामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्री प्रत्यय अविभाव प्रकरणं समाश्रित्य दशमं पत्रं प्रवर्तते। अत्र स्त्री प्रत्यय प्रकरणे डाबुभाभ्याम् अन्यतरस्याम् अन उपधालोपिनो अन्यतरस्याम् इति सूत्रद्वय विचारः इत्यंशम् आश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा आदौ प्रस्तावना, ततः उपोद्घातः, डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रस्य लघु व्याख्यानं, शब्देन्दुशेखररीत्या तत्सूत्रार्थ विचारः, ततः बहुव्रीहौवा इति वार्तिकस्य प्रत्याख्यान प्रकारः, ततः पश्चात् अन उपधालोपिनो अन्यतरस्याम् इति सूत्रस्य लघु व्याख्यानं, नागेशोपाध्यायरीत्या तत्सूत्रार्थ विचारः, अन्ते पाठस्य सारः इत्येते मुख्याः अंशाः भवन्ति अस्मिन् पाठे। अतीते पाठे पंचा इत्यत्र स्त्रियां प्राप्तयोः टाब्ङीपोः वारणम् एकयोगे कर्तव्ये पृथग्योगकरणेन नाम ऋन्नेभ्योङीवषट्स्वस्रादिभ्यः इति एकयोगे कर्तव्ये ऋन्नेभ्योङीपिति पृथक् सूत्रं नषट्स्वस्रादिभिः पृथक् सूत्रम् एवं पृथग्योगकरणेन स्त्रियां यत् प्राप्नोति तन्न इत्यर्थसिद्धिः। तत्र नषट्स्वस्रादिभेद सूत्रस्थ भाष्य प्रामाण्यम् इत्यादिकं सर्वं दीक्षितमहाशयरीत्या विचारितम्। परे तु नाम नागेशोपाध्यायानां सिद्धान्तरीत्या तु भूतपूर्वषट्त्वमादाय अत्र ङीब् निषेधः प्रवर्तते। संज्ञाकृत बहिरंग असिद्धत्वम् अत्र नैव आश्रीयते इति समाहितम्। एतावता पंचा इत्यत्र टाप्रत्ययस्य ङीप्रत्ययस्य च वारणं जातं। ततः परं मनः एवं अनो बहुव्रीहेः इति सूत्रद्वयस्य नाम ऋन्नेभ्यो ङीपिति सूत्रेण यः ङीप्रत्ययः प्राप्तः तस्य ङीप्रत्ययस्य अनेन सूत्रद्वयेन निषेधः उक्तः, तद्विचारः अत्र कृतः अस्ति। तदन्ते पाठस्य सारः इत्येते अंशाः पूर्वतने पाठे अस्माभिः अधीताः। सम्प्रति अस्मिन् पाठे डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रस्य लघु व्याख्यानं, सूत्रे उभाभ्याम् अन्यतरस्याम् इति पदद्वय ग्रहण प्रयोजन विचारः, लघुशब्देन्दुशेखररीत्या सूत्रार्थ विचारः, ततः अन उपधालोपिनो अन्यतरस्याम् इति सूत्रस्य लघुव्याख्यानं, नागेशोपाध्यायरीत्या एतत् सूत्रार्थ विचारः, ततः अनुपधालोपिनो अन्यतरस्याम् इति सूत्रे अन्यतरस्याम् इति पदस्य सार्थक्यम्, अन्ते पाठस्य सारः इत्येते अंशाः विचारयिष्यन्ते। सम्प्रति डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रस्य लघुतया व्याख्यानम् आदौ क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे त्रयोदशं सूत्रमिदं डाबुभाभ्याम् अन्यतरस्याम् इति। अत्र ञाप्रातिपदिकात् इति सूत्रं, स्त्रियाम् इति च सूत्रम् अधिक्रियते। मनः इति सूत्रेण यः ङीप् निषेधः उक्तः, अनो बहुव्रीहेः इति सूत्रेणापि ङीप् निषेधः उक्तः, इतः पूर्वतनं तत् सूत्रद्वयं वर्तते। अतः अस्मिन् सूत्रे नाम डाबुभाभ्याम् इत्यादि सूत्रे उभाभ्याम् इति पदेन पूर्वयोः तयोर्द्वयोः सूत्रयोर्ग्रहणं, मनः इति सूत्रस्य अनो बहुव्रीहेः इति सूत्रस्य च ग्रहणं भवति उभाभ्याम् इति पदेन। सूत्रार्थः एवं भवति, एतत् सूत्रद्वयोपात्ताभ्याम्, एतत् सूत्रमित्युक्ते पूर्वमुक्तं मनः इति सूत्रम् अनो बहुव्रीहेरिति सूत्रं
एतत् सूत्रद्वय उपात्ताभ्यां नाम एतत् सूत्रद्वयेन किमुक्तं ङीप् निषेध उक्तः तत्र डाप् वा स्यात् विकल्पेन डाप् प्रत्ययः भवति इति सूत्रार्थः यथा सीमा दामा सीमन् इति वर्तते दामन् इति वर्तते इदमुभयमपि प्रातिपदिकं नान्तम् अतः ऋण्येभ्यो ङीपिति सूत्रेण स्त्रियां ङी प्रत्ययः प्राप्तः किन्तु मनः मन्नन्ता नङी इत्युक्तत्वात् निषिद्धत्वात् ङीपः निषेधात् ङी प्रत्ययस्य अभावे प्रकृतसूत्रेण डाप् प्रत्यये कृते डाप् इत्यत्र डकारपकरणबन्धलोपे सीमन् आ इति स्थिते तत्र डित्वात् टेः इति सूत्रेण सीमन् इत्यत्र टेः अन् इत्यस्य लोपे सीम् आ सीमा एवं दामन् इत्यत्रापि मनः इति सूत्रेण निषेधात् ऋण्येभ्यो ङीपिति सूत्रेण प्राप्तः ङीप् निषिद्धः ततः प्रकृतसूत्रेण डाबुभ्याभ्याम् इति सूत्रेण डाप् प्रत्यये कृते डकारपकरणबन्धलोपे पूर्ववत् दामन् आ इति स्थिते टेः इति सूत्रेण अन् इत्यस्य टेः लोपे कृते दाम् आ दामा अनया रीत्या सीमा दामा इति द्वौ शब्दौ रमाशब्दवद् अत्र रूपाणि प्रवर्तन्ते सीमा सीमे सीमाः दामा दामे दामाः इति आकारान्त स्त्रीलिङ्गः सीमा शब्दः आकारान्त स्त्रीलिङ्गः दामा इति शब्दः इति अत्र मनः इति सूत्रेण प्राप्तः यो निषेधः तत्र डा प्रत्ययः उक्तः तदनन्तरम् अनोबहुरेः इति सूत्रविषये उच्यते बहुयज्वा इति प्रातिपदिकं कथं बहवः यज्वानः यस्यां नगर्याम् इत्यर्थे बहु जस् यज्वन् जस् इत्यवस्थायाम् अनेकमन्यपदार्थे इति सूत्रेण बहुव्रीहि समासः समासे कृते सति कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञा तेन सुपो धातुप्रातिपदिकसूत्रेण सुपः लुकि सति बहुयज्वन् इति वर्तते नान्तमिदं प्रातिपदिकं तेन ऋण्येभ्यो ङीपिति सूत्रेण स्त्रियां ङी प्रत्ययः प्राप्तः किन्तु अनो बहुव्रीः अन्नन्तात् बहुव्रीः णङीप् इत्युक्तत्वात् ङीप् निषेधे सति प्रकृतसूत्रेण डा भुभाभ्याम् अनितरसूत्रेण डा प्रत्यये कृते सति पूर्वोक्तया रीत्या डकारपकारणबन्धलोपे बहुयज्वन् आ इति स्थिते पूर्ववत् अत्रापि टिलोपे सति टेः इति सूत्रेण टिलोपे सति बहुयज्वु आ बहुयज्वा अत्रापि आकारान्तः स्त्रीलिङ्गः बहुयज्वा इति शब्दः बहुयज्वा बहुयज्वे बहुयज्वाः इत्येवं रीत्या रमाशब्दौ रूपाणि भवन्ति एतावता किं जातं सीमा दामा इत्यत्र मनः इति सूत्रेण ङीप् निषिद्धः नाम तेन प्रकृतसूत्रेण डा प्रत्ययः सञ्जातः एवं बहुयज्वा इत्यत्रापि अनोबहुरेः सूत्रेण ङीप् निषिद्धः प्रकृतसूत्रेण डा प्रत्यये कृते एवं रीत्या रूपाणि सिद्ध्यन्ति इति जातम् अत्र सूत्रे उभाभ्याम् इति वर्तते किम् उभाभ्याम् इति पदम् आवश्यकं वा न वा इत्यत्र उभाभ्यां ग्रहण प्रयोजन विचारः इति अस्मिन् सूत्रे डाबुभाभ्याम् अनितरस्याम् इति सूत्रे मनः अनोबहुरेः इत्यनयोः द्वयोः अनुवृत्तिरस्ति पूर्वमुक्तम् उभाभ्यामित्यनेन तयोर्द्वयोः अनुवृत्तिर्भवति तेन मन्नन्त अन्नन्त बहुव्रीः डापः निमित्तत्वम् इत्यायाति नाम डा प्रत्ययः कदा प्रवर्तते इत्युक्ते उभाभ्याम् इति ग्रहणेन मन्नन्तात् डा प्रत्ययो भवति अन्नन्त बहुव्रीः डा प्रत्ययः भवति इति डा प्रत्ययस्य प्रवृत्तौ इदं निमित्तद्वयं मन्नन्तं प्रातिपदिकम् इत्येकं निमित्तम् एवं अन्नन्त बहुव्रीः इत्यपरं निमित्तं तथा च अस्मिन् सूत्रे उभाभ्याम् इति पदं व्यर्थमेव इति केचन अभिप्रयन्ति तेषाम् आशयः कः इत्युक्ते डावन्यतरस्यां तावदेव सूत्रं भवतु
नाम डा प्रत्ययः विकल्पेन भवति। कस्मात् इत्युक्ते अत्र पूर्वं मनः इति सूत्रेण एवम् अनोबहुरि सूत्रेण किं दृश्यते इति हेतोः प्रकरणात् अनयोरेव द्वयोः सूत्रयोः अत्र लाभः भवति इति हेतोः अस्मिन् सूत्रे उभाभ्याम् इति पदं व्यर्थमेव इति केचन अभिप्रयन्ति। किन्तु अन्ये वदन्ति भोः उभयोरपि अनुवृत्त्यर्थम् अस्मिन् सूत्रे उभाभ्याम् इति आवश्यकमेव। अन्यथा किं स्यात् नाम केवलं डावन्यतरस्याम् इत्युक्ते विकल्पेन डा प्रत्ययः भवति। कस्मात् डा प्रत्ययो भवति इति चेत् सन्निहितत्वात् नाम डाबुभाभ्याम् अन्यतरस्याम् इत्यस्मात् सूत्रात् प्राक् नाम अव्यवहितत्वेन प्राक्तनं सूत्रं भवति अनोबहूरेः इति हेतोः अन्नन्तात् बहूरेरेव डा प्रत्ययः स्यात् मन्नन्तात् प्रातिपदिकात् तु डा प्रत्ययः न स्यात्। अतः तस्यापि ग्रहणार्थम् अस्मिन् सूत्रे उभाभ्याम् इति आवश्यकमेव। अन्यथा पूर्वोक्तया रीत्या सन्निहितत्वात् नाम प्रत्यासत्या अव्यवहितपूर्वं सूत्रं वर्तते हेतोः अनोबहुरित्येव सम्बन्धः स्यात्। उभयोरपि ग्रहणार्थम् अत्र उभाभ्याम् इति आवश्यकमेव इति अन्ये वदन्ति। एवं स्थिते अत्र प्रश्नः पूर्वसूत्रद्वयेन ङीप् निषेधः विहितः प्रकृतसूत्रेण डाब् विहितः। पुनरपि वदामि पूर्वसूत्रद्वयेन इत्युक्ते मनः एवम् अनोबहूरेः इति सूत्रद्वयेन ङीप् निषेधो विहितः। नाम ऋण्येभ्यो ङिप् सूत्रेण प्राप्तयः ङीप् तस्य निषेधः उक्तः। प्रकृतसूत्रेण डा प्रत्ययः विधीयते डाबुभाभ्याम् इत्यादिना सूत्रेण। तथा च सामर्थ्यादेव पर्यायः सिद्ध्यति अन्यतरस्याम् इति किमर्थम् इति। एतावत्पर्यन्तम् उभाभ्याम् इति पदं किमर्थम् इति शङ्का कृता तत्र समाधानम् उक्तम्। यदि उभाभ्याम् इति पदस्य अभावे सन्निहितत्वात् अनोबोहोरित्येव अनुवृत्तिः स्यात् न तु मनः इति सूत्रस्य। अतः उभयोरपि अनुवृत्त्यर्थं सूत्रे उभाभ्याम् इति पदम् आवश्यकमेव इति पूर्वमुक्तम्। इदानीम् अन्यतरस्याम् इति पदविचारे चर्चा क्रियते। पूर्वसूत्रद्वयेन ङीं निषेधः विहितः, प्रकृतसूत्रेण डा प्रत्ययो विधीयते। अतः तत्र कथं भवति इत्युक्ते पूर्वसूत्रद्वयं भगवता पाणिनिना उक्तमिति हेतोः तत्र अवश्यं ङीप् निषेधः भवत्येव। इदमपि सूत्रं पाणिनिना प्रोक्तमिति हेतोः डा प्रत्ययो भवति। अतः सामर्थ्यात् सूत्रारम्भ सामर्थ्यादेव पर्यायः सिद्ध्यति। नाम कदाचित् ङीप् निषेधः कदाचित् डाप् इति सिद्धे सति अन्यतरस्याम् इति पदस्य का वा आवश्यकता इति प्रश्नः। समाधानमुच्यते भोः भवदुक्तं सत्यं, किन्तु अस्मिन् सूत्रे डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रे अन्यतरस्याम् इति योगविभागः क्रियते। द्वितीये सूत्रे नाम विभक्ते सूत्रे मनः इति पदस्य अनुवृत्तिः नास्ति। तथा च सूत्रार्थः भवति अन्नन्तात् बहूरेः वा डाब् स्यात् इति। अत्र जागृते अवलोक्यतां डाबुभाभ्याम् अन्यतरस्याम् इति पूर्वं यः अर्थः उक्तः स एव अर्थः। नाम सूत्रद्वयोपात्ताभ्यां वा डाब् स्यात् सत्यं, किन्तु इदानीं विभक्तं यद्वितीयं सूत्रं वर्तते अस्मिन् सूत्रे तु मनः इति पदस्य अनुवृत्तिः नास्ति, केवलम् अन्नन्तबहूरेः अनुवृत्तिः। तथा च अन्नन्तात् बहूरेः वा डाब् स्यात्। पूर्वेणैव डा प्रत्ययसिद्धे नाम योगविभागात् प्राक् यत् वस्तुतः सूत्रं वर्तते तेनैव सूत्रेण डा प्रत्ययः सिद्ध्यति किल इति चेत् ङीपासः विकल्पाय इदम्। कथम् इत्युक्ते अन उपधालोपिनो अन्यतरस्याम् इति ङीप् वक्तुं शक्यते, किन्तु तत् नियमार्थं नाम अत्र ङीबपि भवति एवं डाप् प्रत्ययोपि भवति इति कथनार्थं योगविभागस्य आवश्यकता इति। किन्तु ङीप् प्रत्ययस्तु अग्रिमसूत्रं वर्तते अनौपधालोपिनो अन्यतरस्यां, तेन सूत्रेण साधयितुं शक्यते किल। सत्यं भवदुक्तरीत्या
अनुपधालोपिनो अन्यतरसूत्रेण साधयितुं शक्यते, किन्तु तत्सूत्रं नियमार्थं भविष्यति। कोसो नियमः इत्युक्ते अन्नन्ते योऽसौ विकल्पः, नाम अन्नन्तबहुव्रीहौ यः अयं विकल्पः वर्तते। कः विकल्पः? अनुपधालोपिनो अन्यतरस्यामिति सूत्रेण हितः ङीप् विकल्पः, सः उपधालोपिनः एव भवति। यत्र उपधालोपो नास्ति तत्र तु इदं न प्रवर्तते इति कथनार्थं प्रयोगविभागस्य इदं प्रयोजनं भवति, नियमार्थं तत्सूत्रं भवति इत्युक्तम्। एवञ्च बहुधीवर्यौ बहुधीवानौ बहुधीवे रूपत्रयं सिद्ध्यत्येव। कथम् इत्युक्ते बहवः धीवानः यस्यां नगर्यां सा इति वर्तते। बहुधीवन् इति बहुव्रीहि समासः पूर्वमुक्तं। बहुजस्सु धीवनजस् इत्यवस्थायाम् अनेकवनिदारसूत्रेण बहुव्रीहि समासः, कृत्यन्तसमासाश्च प्रातिसंज्ञा, तत्र प्रातिपदिकत्वेन सुब्लुग् भवति बहुधीवन् इति स्थिते अन्नन्तत्वात् तत्र ङीप् प्रत्यये प्राप्ते सति अनो बहुव्रीहि सूत्रेण तन्निषेधः उक्तः। डावुभाभ्यामदरसः सूत्रेण पुनः डावपि उक्तः। तेन किं भवति इत्युक्ते किञ्च बहुधीवर्यौ नाम वनोर्च वन्नन्तात् प्रातिगात् ङीप् स्यात् रस्य अन्तादेशः बहुधीवन् इत्यत्र वन्नन्तता वर्तते हेतोः ङीप् रेफयोः बहुधीवर्यौ। अनन्तरं नान्तत्वे तु बहुधीवानौ, डापि तु बहुधीवे इत्येवं रीत्या नाम द्विवचनं किमर्थमत्र दत्तम् इत्युक्ते रूपस्पष्टता अत्रैव भवति। एकवचने तु केवलं बहुधीवा इति, नाम नान्तत्वेपि बहुधीवा राजा इतिवत्, डावन्तत्वे बहुधीवा इत्येव भवति रमाशब्दवत्। अतः स्पष्टप्रतिपत्त्यर्थमत्र रूपत्रयं प्रदर्शितम्। अतः बहुव्रीहौ वा इति यद्वार्तिकम् उक्तं भगवता कात्यायनेन तत्तु वार्तिकं न अपूर्वं वार्तिकम्। अनया रीत्या योगविभागे कृते सति अनुपधालोपनान्तरस्य सूत्रं यदा नियमार्थं भवति तदानीं किं भवति? अन्नन्तात् बहुव्रीहेरेव इत्यादि नियमार्थेन साधनेन इदं वार्तिकम् अपूर्वं नास्ति, एतत् सिद्धार्थस्य अनुवाद एव इति। एवं स्थिते पूर्वमुक्तम् अनुपधालोपनो अन्यतरस्य सूत्र नियमार्थं भवति। कोसो नियमः इत्युक्ते अन्नन्तात् बहुव्रीहेः यदि ङीप् स्यात् तर्हि उपधालोपिनः एव इति। एवं कथनेन यथा बहुयज्वा इत्यत्र उपधालोपः भवति, तत्र ङीप् बहुयज्वा इत्यादिषु। प्रकृते किं जातं? सुपर्वा इत्यत्र नाम शोभनानि पर्वाणि यस्यां सा, एवं चारूणि चारुचारुणी चारूणि चारूणि पर्वाणि यस्यां सा इत्यत्र किं जातं? सुपर्वन् इति प्रातिपदिकम्। अत्र अनुपधालोपनसूत्रस्य प्रवृत्तिः नास्ति। कुतः इत्युक्ते उपधायाः लोपः यत्र भवति तत्रैव ङीप् इत्युक्तत्वेन सुपर्वन् इत्यत्र उपधायाः लोपः नाम अल्लोर्वः इति सूत्रेण उपधाभूतस्य अनहाकारस्य लोपः नैव भवति। कुतः? न संयोगाद्वमन्तात् यत्र वान्तमान्तसंयोगः भवति। सुपर्वन् इत्यत्र वान्तसंयोगः अस्ति, चारुपर्वन् वान्त, अत्र तु न संयोगाद्वमन्तात् इति सूत्रेण निषेधात् अत्र उपधालोपः नास्ति इति हेतोः अत्र तु अनुपधालोपिन एव, यत्र उपधालोपः तत्रैव इति। एवञ्च चारुपर्वा इत्यादौ डाप् ङीप् निषेधावेव। जाग्रते श्रूयतां, चारुपर्वा सुपर्वा इत्यत्र डाप् प्रत्ययः भवति, एवं ङीप् निषेधस्य भवति तावदेव। नाम सुपर्वा सुपर्वाणौ सुपर्वाणः, सुपर्वा सुपर्वे सुपर्वाः। अत्र अनुपधालोपनान्तरसूत्रं न प्रवर्तते। कुतः इत्युक्ते अन्नन्तत्वेपि सुपर्नित्यस्य अन्नन्तत्वेपि उपधालोपस्य अभावात्। अतः योगविभागद्वारा एतत् प्रयोजनसिद्धये अस्मिन् सूत्रे अन्यतरस्यां ग्रहणम् आवश्यकमेव इति। एतावत्पर्यन्तं लघुव्याख्यानं कृतं प्रकृतसूत्रस्य, नाम उभाभ्यां ग्रहणं किमर्थम्, अन्यतरस्यां ग्रहणं किमर्थम् इति विषये। सम्प्रति लघुशब्देन्द्रशेखरीत्या सूत्रार्थविचारः एवमस्ति।
डाबुभाभ्याम अन्यतरस्याम उभाभ्यां ग्रहणाभावे स्पष्टं जागृत्या श्रूयता उभाभ्यां ग्रहणाभावे सन्निहितस्य अनः एव अनुवृत्तिः संभाव्येत वचन सामर्थ्याद् डाब्गी निषेधयोः पर्याये सिद्धे अन्यतरस्याम् इति स्पष्टार्थम् एतावता किं जातम् अनेन पंक्तिद्वयेन किं जातम् इत्युक्ते उभाभ्यां ग्रहणस्य प्रयोजनं प्रदर्शितम् अन्यतरस्याम् इति नावश्यकमेव इति उक्तम् भाष्ये तु अन्यतरस्यां ग्रहणं वाक्यभेदेन इत्युक्ते योगविभागेन अनोबहूरेः इत्यनुवर्त्य नाम विभक्तं यत् सूत्रं द्वितीयं सूत्रं तत्र अनोबहुरी इत्यनुवर्त्य पक्षे ऋण्येभ्यो इति ङीबर्थम् एवञ्च अनवुपधालोपनो अन्यतरस्याम् इति सूत्रं नियमार्थमिति बहुधीवरी इत्यत्र ऋण्येभ्य इति ङीप् सिद्ध्यति इति तत्संयोगेन रेफादेश सिद्ध्यति इति बहुरी हव्वा इति वचनं प्रत्याख्यातम् अनवुपधा इति सूत्रं ऋण्येभ्य ङीप् इत्यस्यैव अनुवादः इति नियमस्य विधिमुखेन प्रवृत्तावपि न दोषः इति शेखरकाराणां पंक्तेः सम्प्रति एतासु पंक्तिषु पूर्वं यः अर्थः उक्तः लघुव्याख्याने सः अर्थः स्फुटं प्रतीयते नाम तत्र लघुतया यः अर्थः उक्तः नागेशपङ्क्तिषु अयम् अर्थः दृश्यते नाम नागेशोपाध्यायानाम् अयम् आशयः भवति उभाभ्याम् इति पदस्य अभावे सन्निहितत्वात् अनोबहुरेः इत्येव अनुवर्तेत तत्रैव डाप् स्यात् मन्नन्तात् तु डाप् न स्यात् अतः उभाभ्याम् इति ग्रहणम् अनन्तरं बहुरीहव्वा इति वार्तिककारमतमाश्रित्य उक्तं वचनसामर्थ्यात् इति निषेधडापोः वचनसामर्थ्यात् इत्यर्थः यदि डाप् नित्यः स्यात् नाम अन्यतरस्याम् पदग्रहणाभावे डाप् नित्यः भवति यदि नित्यः स्यात् चेत् तर्हि मनो डाबनो बहुव्रीहेः इति ङीपो बाधकतया डापं विदध्यात् न तु ङीप् निषेधमपि इत्याशयः वार्तिकाराणाम् अतः वार्तिकाराणां मते एवं रीत्या प्रतिपादनम् भाष्यकारमतम् आश्रित्य उक्तं भाष्ये तु अन्यतरस्यां ग्रहणम् इत्यादि नाम नागेशोपाध्येन किं कृतम् इत्युक्ते तत्र सामर्थ्यात् इत्युक्तम् अन्यतरस्यां ग्रहणं सामर्थ्यात् इति भाष्यकाराः किं वदन्ति अन्यतरस्यां ग्रहणं वाक्यभेदेन इत्युक्ते योगविभागेन अन्नन्तबहुव्रीहेः वा ङीप् इत्यर्थः ङीपो अभावे निषेधडापोः पर्यायेन प्रवृत्तिः इति रूपत्रयेण तत्र भवति एवं स्थिते ङीप् अत्र न अपूर्वः नाम अनेन योगविभागेन यः ङीप् सः न अपूर्वः निषिद्धस्यैव पुनः प्रसवः एवञ्च अनौपधालोपिनो अन्यतरस्यां योगविभागेन विसिद्धे सति अनौपधालोपिनो अन्यतरसूत्र नियमार्थं भवति अन्नन्तात् बहुव्रीहेः यदि विकल्पेन ङीप् प्रत्ययः भवति तदा उपधालोपिनः एव इति अतः बहुधीवरी इत्यत्र नान्तत्वात् ङीप् तत्संयोगेन वनोर्चयित सूत्रेण रादेशस्य सिद्ध्यति अतः एतादृशप्रयोजनसिद्ध्यर्थं कृतं बहुव्रीहव्वा इति वार्तिकं भगवता भाष्यकर्ता प्रत्याख्यातम् एवं स्थिते कथं बहुव्रीहव्वा इति वार्तिकं प्रत्याख्यातम् इत्यत्र किञ्चित् भाष्यग्रन्थस्य विलोकने एवम् अस्ति डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रे भाष्ये एतद्वार्तिकप्रत्याख्यानप्रकारः एवं रीत्या अस्ति इदं खलु अन्यतरस्यां ग्रहणं शक्यमकर्तुम् इदं खलु इत्युक्ते डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रे अन्यतरस्याम् इति यत् पदं श्रूयते तत् शक्यम् अकर्तुं नाम अनावश्यकम् इति चेत् इदमपि अवश्यं कर्तव्यं भोः अस्य पदस्य आवश्यकता अस्ति एव किं प्रयोजनम् इति चेत् डाप् प्रतिषेधाभ्यां मुक्ते ङीब् रावपि यथा स्यात् नाम अनोर्चयित सूत्रेण
बहुधीर इत्यादिषु ङीब्रावपि यथा स्यात् रविधाने बहुव्रीहेः उपसंख्यानं चोदितं नाम बहुव्रीहव्वा इति तत् न वक्तव्यं भवति इति स्पष्टं तत्र भगवता भाष्यकृता बहुव्रीहव्वा इति वार्तिकं प्रत्याख्यातम् इत्यत्र इदं भाष्यमेव प्रमाणम् एतद् भाष्य परिशीलनेन स्पष्टमिदं ज्ञायते यत् तत् वार्तिकं प्रत्याख्यातमेव सम्प्रति प्रश्नः भवति एतावता अनौपधालोपनो अन्यतरस्यामिति सूत्रस्य नियमार्थत्वं प्रतिपादितं नाम अन्नन्ताद् बहुव्रीहेः यदि ङीप् स्यात् तर्हि उपधालोपन एव अतएव सुपर्वा चारुपर्वा इत्यत्र न संयोगाद् वमन्तादित्य निषेधस्य सद्भावेन तत्र अकारस्य लोपः न भवति इति हेतोः तत्र अयं नाम ङीप् न प्रवर्तते इत्युक्तं सत्यं ज्ञातम् एतावत् किं जातम् अनौपधालोपिनो अनितरं सूत्र नियमार्थत्वम् इति सिद्धं सम्प्रति प्रश्नः अस्ति नियमसूत्राणां निषेधमुखेन प्रवृत्तिः इति एकः पक्षः नाम नियमः यत्र क्रियते तस्य नियमस्य प्रयोजनं किम् इत्युक्ते इतरव्यावृत्तिः फलं यत्र कुत्रापि पतिस्समास एव इति सूत्रं नाम पतिशब्दः समासे एव घ्यसंज्ञको भवति इत्युक्ते यत्र तु समासो न नाम केवलं पतिशब्द एव श्रूयते तत्र घ्यसंज्ञायाः अभावः इति तद्रीत्या निषेधमुखेन प्रवृत्ति इति पक्षः तदानीं वार्तिकं प्रत्याख्यातम् अङ्गीक्रियते किन्तु विधिमुखेन प्रवृत्तिः इति पक्षः सिद्धान्ततः पक्षः तदानीं ऋण्येभ्यो ङीप् इति प्रकरणान्तरस्थः एव ङीप् इति कथं प्रत्याख्यानसम्भवः इति नाम नियमसूत्राणां निषेधमुखेन प्रवृत्तिः इति पक्षे वार्तिकं प्रत्याख्यातुं शक्यते किन्तु नियमसूत्राणां विधिमुखेन प्रवृत्तिः इत्यपि पक्षः वर्तते तदानीं वार्तिकं प्रत्याख्यातुं न शक्यते किल इति प्रश्नः समाधानोक्तम् अनवुपधालोपिनो अन्यतरस्याम् इति विधिः ऋण्येभ्य ङीप् इति प्रकरणस्थस्यैव अनुवादः अतः नियमस्य विधिमुखेन प्रवृत्तावपि नास्ति कश्चित् दोषः निषेधमुखेन वा भवतु एवं विधिमुखेन वा नियमसूत्राणां प्रवृत्तिर्भवतु उभयतापि दोषः नास्त्येव एतावता डाबुभाभ्यां इति सूत्रस्य विचारः सम्पन्नः सम्प्रति अनौपधालोपनो अन्यतरस्याम् इति सूत्रस्य लघुव्याख्यानम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे अष्टाविंशतितमिदं सूत्रम् अनौपधालोपिनो अन्यतरस्याम् इति अनः उपधालोपिनः अन्यतरस्याम् इति पदविभागः त्रिपदं सूत्रमिदम् अत्र ज्ञाप्रातिपदिकात् इति सूत्रं स्त्रियाम् इति सूत्रम् अधिक्रियते बहुव्रीहे रोधसो ङीष् इत्यस्मात् सूत्रात् बहुव्रीहेः इति पदम् अनुवर्तते संख्याव्ययादेर्ङीप् इति सूत्रात् ङीप् इति पदम् अनुवर्तते एवं च अनुवृत्तिः जाता सम्प्रति अस्मिन् सूत्रे अनः इति यत् पदं वर्तते तत् पदं बहुव्रीहेर्विशेषणं भवति तेन येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिर्लभ्यते तथा च अन्नन्ताद् बहुव्रीहेः उपधालोपिनः वा ङीप् स्यात् इति सूत्रार्थः वा ङीप् इति कथनेन विकल्पेन ङीप् पक्षे डाबुभाभ्याम् अनन्तरस्यां सूत्रेण डाप्रत्ययो भवति सोऽपि वैकल्पिकः तेन ङीप् निषेधोऽपि भवति इति नाम अनेन सूत्रेण ङीप् प्रत्ययः भवति तदनन्तरं पक्षे नाम ङीप् वैकल्पिकः ङीप् अभावपक्षे डा प्रत्ययः सोऽपि वैकल्पिकः तेन अनोबहुरिसूत्रेण ङीप् निषेधोऽपि भवति इति रूपत्रयम् यथा बहुराज्ञी बहुराजा बहुराजा कथं बहवः राजानः यस्यां नगर्याम् इत्यस्मिन्नर्थे बहुजस् राजञ्जस् अनेकमनिदार्थे बहुरी समासः प्रातिसंज्ञा सुब्लुक् बहुराजन् इति वर्तते अत्र
वस्तुतः उरण्येभ्योगेभिर्सूत्रेण नित्यं ङी प्रत्यय प्राप्ते प्रकृतसूत्रेण अनुपधालोपिनो अनन्तरसूत्रेण विकल्पेन ङी प्रत्यय कृते बहुराजन् ई अल्लोपः अकारस्य लोपे बहुराजन् ई तत्र स्तोश्च हुश्चुत्तं जयोर्ज्ञः बहुराज्ञी इति। अयं ङी वैकल्पिकः। यदा ङीप् नास्ति डाब् उभाभ्याम् अनन्तरसूत्रेण डाब् प्रत्यय कृते बहुराजन् डाब् डकार प्रकरणं बहुराजन् अ डित्वात् टिलोपे अन्न इत्यस्य बहुराज आ बहुराजा डा प्रत्योपि वैकल्पिकः तेन तदभावे राजनशब्दो तु बहुराजा बहुराजानो बहुराजानः इत्येवं रीत्या बहुराज्ञी बहुराज्ञो बहुराज्ञः इत्यत्र ईकारान्त स्त्रीलिङ्गः बहुराज्ञी शब्दः गौरी शब्दो रूपाणि बहुराजा बहुराजे बहुराजाः इति डा प्रत्यये सति क्रमशब्दो रूपाणि भवन्ति। बहुराजा बहुराजानो बहुराजानः इति राजनशब्दोच्च रूपाणि भवन्ति इति त्रीणि रूपाणि अत्र सिद्ध्यन्ति। अत्र प्रश्नः इदं सूत्रं मास्तु। किं सूत्रम्? अनोबधालोपनसूत्रं मास्तु। अनो बहुव्रीः इति निषेधं बाधित्वा वा डा प्रत्ययः प्रवर्तते। डाबभावे ङीप् अन्यतरस्यां ग्रहणेन उभयोरभावे नकारान्तं च सिद्ध्यति। अतः जाग्रते श्रूयताम्। अनो बहुव्रीः इति सूत्रेण यः ङी प्रत्ययस्य निषेधः उक्तः तं निषेधं विकल्पेन बाधते डाप्। एतावत् किं जातं? विकल्पेन इति कदाचित् ङीप् भवति कदाचित् डाप् च भवति। डाबपि वैकल्पिकः एतावता नकारान्तं च सिद्ध्यति इति हेतोः अस्य सूत्रस्य का वा आवश्यकता? अतः अभीष्टं यद् रूपत्रयम् एतत् सूत्र अभावेपि सिद्ध्यते वा इति सूत्रं किमर्थम् इति चेत् पूर्वमागतं समाधानं किम् इत्युक्ते अनुपधालोपिनि सुपर्वा इत्यादौ ङीव्वारणाय इदं भवदुक्तं सत्यम्। एतत् सूत्राभाव रूपत्रयं सिद्ध्यति किन्तु सुपर्वन् इत्यत्रापि अत्रापि नाम एतत् सूत्रस्य अभावे भवदुक्तरीत्या अत्रापि रूपत्रयं स्यात् तद्वारणार्थम् इदं सूत्रम् आवश्यकम् इति समाधानम्। अत्र सूत्रे अनः इत्युक्ते बहुमत्स्या इत्यादौ बहुव्रीहौ नङि नाम अनौपधालोपनो अनितरस्याम् इति सूत्रे अनः इति विशेषणस्य सार्थक्यं ये उपधालोपनस्य सार्थक्यं च प्रदर्श्यते। इदानीं बहवः मत्स्याः यस्यां सरस्याम् इति वा तद्रीत्या इत्यस्मिन् अर्थे बहुव्रीहि समासे समासंज्ञा प्रातिसंज्ञा सुब्लकि बहुमत्स्य इति वर्तते। अत्र जाग्रते श्रूयताम् उपधालोपः मत्स्यशब्दे अस्ति। कथं? सूर्यतिष्यागत्स्य मत्स्यानां य उपधायाः इति सूत्रेण मत्स्य इति शब्दे यः यकारः वर्तते तस्य यकारस्य लोपे निमित्तं वर्तते। अतः यदि अत्र केवलम् अस्मिन् सूत्रे अनौपधालोपिनो अन्यतरस्यां सूत्रे अनः इति त्यक्त्वा केवलम् उपधालोपिनो अन्यतरस्यां तावदेव उच्यते चेत् अत्रापि उपधालोपयोग्यता अस्ति इति हेतोः अनेन सूत्रेण ङी प्रत्ययः स्यात्। तद्वारणार्थम् अनः इत्युक्ते तु बहुमत्स्य इति शब्दः अन्नन्तः नास्ति इति हेतोः इदं सूत्रं न प्रवर्तते इति। अनन्तरम् उपधालोपिनः इत्युक्तम्। इदं तु पूर्वमागतमेव। तेन किं भवति? केवलं सूत्रे उपधालोपिनः इति अनुक्त्वा अनोन्यतरस्यां तावदेव उच्यते चेत् तर्हि सुपर्वन् अन्नन्तं वर्तते बहुव्रीहिश्च वर्तते अत्रापि ङी प्रत्ययः स्यात्। उपधालोपिनः इत्युक्ते तु पूर्वमुक्तया रीत्या रसंयोगात् वमन्तात् निषेधात् अत्र अल्लोपनिसूत्रेण अकारस्य लोपः नास्ति। एतावता इदं प्रातिपदिकम् उपधालोपि न भवति न उपधालोपयोग्यता अत्र नास्ति इति हेतोः अस्य सूत्रस्य अप्रवृत्या ङीप् न प्रवर्तते। अतः अयं न उपधालोपि इति हेतोः न ङीप् किन्तु डा प्रत्ययः एवं तत् ङी प्रतिषेधश्चेत् रूपद्वयमेव अत्र सिद्ध्यति। सम्प्रति शेखररीत्या सूत्रार्थः अन उपधालोपिनो अन्यतरस्यां बहुव्रीः रोधसोङीष् इत्यतः बहुव्रीहेरिति संख्याव्ययादेर्ङीप् इत्यतः ङीप् इति च अनुवर्तते। अनुपसर्जनात् इत्यनुवृत्तमपि अत्र न सम्बध्यते।
तस्य गृह्यमाणविशेषणतया नाम सम्प्रति प्रश्नः कः इत्युक्ते अत्र उपसर्जनं भवति किल नाम बहुराजन् इत्यत्र इत्युक्ते अनुपसर्जनादित्यनुवृत्तमपि अत्र न सम्बध्यते तस्य गृह्यमाणविशेषणतया गृह्यमाणस्य च अन्नन्तबहुव्रीहौ अनुपसर्जनस्य असम्भवात् अतः अयं निषेधः नाम अधिकारः अत्र न प्रवर्तते ध्वनितञ्चेदं वनोर्जयितसूत्रे भाष्ये तत्र हि अणो बहुव्रीहेः इत्यनन्तरम् उपधालोपिनो वा इति न्यासः प्रदर्शितः इत्येवं रीत्या शेखरकारेण अत्राशयः पूर्वं यः अर्थः उक्तः स एव अर्थः नागेशपङ्क्तिषु विलोक्यते अनन्तरम् अन्यतरस्यां ग्रहणस्य सार्थक्यं शेखरकारैः कथमुक्तं चेत् विध्यर्थमिदम् अन्यतरस्यां ग्रहणं तु अनुपधालोपि सुपर्वा इत्यादौ सावकाशयोर्डाप्रतिषेधयोः उपधालोपिनी अनवकाशेन ङीपा बाधो मा भूत् इति अन्यथा विधान सामर्थ्येन त्रयाणां पर्यायसिद्धौ तद्वैयर्थं स्पष्टमेव इति शेखरकाराणां पङ्क्तेः अत्र नागेशोपाध्यायेन आशयः वनोरच इति सूत्रभाष्यग्रन्थे रविधौ बहुव्रीहेरुपसङ्ख्यानम् इति नाम तत्र कौमुद्यां कथं वर्तते बहुव्रीहेर्वा इति भाष्ये एवं रीत्या वर्तते रविधौ बहुव्रीहेरुपसङ्ख्यानं तद्वार्तिकरीत्या अनुपधालोपनो अनन्तरस्यां सूत्रं विध्यर्थं भवति विधानसामर्थ्यात् ङी निषेध डापां त्रयाणां सिद्धौ अन्यतरस्यां व्यर्थम् इति तु न कुतः अनुपधालोपिनि सुपर्वा इत्यादौ सावकाशौ डाप् प्रतिषेधौ डापः सार्थक्यमस्ति प्रतिषेधस्यापि अवकाशः अस्ति उपधालोपिनि बहुराज्ञी इत्यादौ अनवकाशाङ्गी प्राप्तः तेन बाधः मा भूदिति अन्यतरस्याम् इति आवश्यकमेव अनया रीत्या अनुपधालोपनन्तरस्यां सूत्रार्थविचारः सम्पन्नः एतावता अस्मिन् पाठे किमस्माभिरधीतम् इत्युक्ते डाबुभाभ्याम् अन्यतरस्यामिति सूत्रस्य लघुव्याख्यानम् अस्मिन् सूत्रे उभाभ्याम् इति विशेषणस्य अन्यतरस्याम् इति पदस्य च प्रयोजनं विचारितं शेखररीत्या सूत्रार्थविचारः विहितः तत्र वार्तिकाराणां मते अन्यतरस्यां ग्रहणस्य स्पष्टार्थता भाष्यकाराणां रीत्या तु तस्य प्रयोजनप्रदर्शनं बहुव्रीहौ नाम योगविभागः कृतः इति बहुव्रीहौ इति वार्तिकप्रत्याख्यानप्रकारः तदनन्तरम् अनुपधालोपिनो अनन्तरस्यां सूत्रस्य लघुव्याख्यानं नागेशोपाध्यायरीत्या एतत् सूत्रार्थविचारः एवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्।